आरम्भं करोतु महोदय। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुमूर्तिस्मरे नित्यं गुरुर्नामाशिराजपेत् गुरुराज्ञा प्रकृवीत गुरुरन्ये न भावयेत्। गुरुरेको जगत् सर्वं ब्रह्म विष्णु शिवात्मकं गुरोर्परतरं नास्ति तस्मात् सम्पूजयेत् गुरुं। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। धन्यवादः। धन्यवादः महोदय। अस्तु, विरामात् अनन्तरं पुनः स्वागतमस्ति सर्वेभ्यः। गतवर्गे वयं किं दृष्टवन्तः? कस्य श्लोकस्य अन्वयरचनां दृष्टवन्तः? कोऽपि स्मरति वा? उत्तिष्ठ तद् उत्तिष्ठ वत्सेति। तत्र सारांशं किं? श्लोकस्य सारांशं किम्? श्लोकस्य सारांश कुम्भोदर वदति, आशीर्वचन ददाति। सो सिंहस्य स्थाने कुम्भोदरः अस्ति। सः मातृवात्सल्यं न सिंहस्य स्थाने नन्दिनी भवति। नन्दिनी सिंहः एव कुम्भोदरः। आमां सारी चिन्ता न वदतु, अग्रे वदतु कृपया। सो नन्दिनीं मातृवात्सल्येन वदति, वत्स उत्तिष्ठः उत्तिष्ठ इति उक्तवती। तदनन्तरं किं भवति इति अद्य पश्यामः। कः कर्तुम् इच्छति? अहं प्रयत्नं उत्तमं, करोतु। तं विस्मितं धेनुः उवाच साधो मायां मयि उद्भाव्य परीक्षितोऽस्मि। प्रथमं श्लोकः यथा अस्ति तथा एव पठतु। तदनन्तरं वयं पदच्छेदं कुर्मः। तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽसि। ऋषिप्रभावान्मयि नान्तकोऽपि प्रभुः प्रहर्तुं किमुतान्यहिंस्राः। उत्तमं। पुनः एकवारं सम्पूर्णं पठतु। तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽस्मि। ऋषिप्रभावान् मयि नान्तकोऽपि प्रभुः प्रहर्तुं किमुतान्यहिंस्राः। तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽसि। ऋषिप्रभावान् मयि नान्तकोऽपि
प्रभुः प्रहर्तुं किमुतान्यहिंस्राः। अत्र नन्दिनी अग्रे वदति विस्मितं तं विस्मितं धेनुः उवाच। तं विस्मितं कस्य विषये अस्ति? दिलीपस्य विषये। दिलीपः विस्मितः चकितः तम् उद्दिश्य धेनुः उवाच। किं वदति धेनुः अग्रे? आ, मायां मया उद्भाव्य परीक्षितः असि। अहं भवतः परीक्षां कृतवती। कथं परीक्षां कृतवती दिलीपस्य? मायां सत्यं मायरूपेण सिंहरूपेण। सिंहरूपेण आद- मायासिंहं निर्माय दिलीपः किं कर्तुम् इति दृष्टवती। दिलीपः स्वस्य शरीरं त्यागं। त्यक्तुं आ, वदतु वदतु। सारी त्यक्तुम् इच्छति ऐसे। सत्यं सत्यं। अतः वदति नन्दिनी एक्स्प्लेनेशन् ददाति। मायां मायारूपेण अहं भवतः परीक्षां कृतवती। ऋषिप्रभावात् अन्तकः न अन्तकः अपि। अन्तकः इत्युक्ते कः? डार्क्नेस कः अन्तं करोति? प्राणिनाम् अन्तं कः करोति? यमराज। यमः। मम कृते ऋषेः आशीर्वादमस्ति। तद्वारा यमः अपि मां किमपि न कर्तुं शक्नोति। अन्ये क्रूरजन्तवः किमपि न। यदि यमः एव किमपि न कर्तुं शक्नोति, अन्ये प्राणिनः किमपि न कर्तुं शक्नोति इति नन्दिनी वदति। तदेव श्लोकस्य तात्पर्यम्। अवगतम्? अस्तु, अग्रे पठतु। सामान्यार्थः। सिंहस्य अदर्शनेन आश्चर्यचकितं राजानं नन्दिनी उक्तवती, हे सज्जन, अहं तु भवतः परीक्षां कृतवती। वसिष्ठस्य तपोबलात् यमः अपि मां किमपि न कर्तुं शक्नोति इति। तत्र राजानां न राजानं राजानं। विभक्ति। अवगतम्? सर्वेभ्यः अवगतं वा? सर्वैः अवगतं वा? अस्तु, पदविच्छेदं करोतु। तं विस्मितं धेनुः उवाच, साधो मायां मयि उद्भाव्य परीक्षितः असि। अत्र एकवारं पुनः वदतु। अत्र किम् अस्ति? मया उद्भाव्य। मयि उद्भाव्य न मया। मया उद्भाव्य। मया उद्भाव्य created by me. ऋषि प्रभावात् मयि न अन्तकोऽपि प्रभुः प्रहर्तुं किम्। अत्र किमुत इति नूतनं पदमस्ति। किमुत एकमेव पदम् अव्ययम् अस्ति। किमुत किमुत अन्यहिंस्राः। किमुत अन्यहिंस्रायः। सत्यम्। अत्र न अन्तकः अपि।
अन्तकोऽपि न, तत्रापि विच्छेदं कर्तुं शक्नुमः, न अन्तकः अपि। तं विस्मितं धेनुः उवाच साधो मायां मया उद्भाव्य परीक्षितः असि ऋषिप्रभावात् मयि न अन्तकः अपि प्रभुः प्रहर्तुं किमुत अन्यहिंस्राः। सन्धिकार्यं करोतु। धेनुः उवाच विसर्गस्य उत्वं मया उद्भाव्य गुणसन्धिः मया परीक्षित असि परीक्षितः असि। सो विसर्गस्य उत्वं पूर्वरूपसन्धिः अपि अस्ति। गुण अपि अस्ति वा? परीक्षितः असि विसर्गस्य स्थाने उत्वम् अस्ति। उत्वं परीक्षितोऽसि। सो गुणसन्धि अपि अस्ति। ऋषिप्रभावात् मयि, so that is अनुनासिकसन्धि। प्रभावात् मयि, प्रभावान् मयि, न अन्तकः अपि। So न अन्तकः is सवर्णदीर्घसन्धि। अन्तकः अपि विसर्गस्य उत्वं गुणसन्धि पूर्वरूपसन्धिः। प्रभुः प्रहर्तुं उपध्मानीयं किमुत अन्यहिंस्राः सवर्णदीर्घसन्धि। तं विस्मितं अनुस्वारसन्धि, विस्मितं धेनुः अपि अनुस्वारसन्धि, मायां मायोद्भाव अनुस्वारसन्धिः। प्रहर्तुम् अत्रापि प्रहर्तुं किमुत अन्यहिंस्राः। सत्यं। धेनुः उवाच विसर्गस्य रेफादेशः मया उद्भाव्य गुणसन्धि परीक्षितः असि अन्तकः अपि। अत्र विसर्गस्य उत्वं गुण पूर्वरूप अपि अस्ति, लेखिष्यामि। अनुनासिकसन्धि अत्र अस्ति। प्रभावान् मयि सवर्णदीर्घसन्धि अत्र अस्ति। अनुस्वारसन्धिः। त्वं विस्मितं धेनुः माया मया प्रहर्तुं किमुत। अस्तु, उत्तमम्। अग्रे व्याकरणांशान् करोतु। महोदय, I just lost the screen. One minute. I'm just trying to get it back. चिन्ता नास्ति। तं it is दकारान्त पुल्लिङ्गः। अस्मत् तद् शब्दः द्वितीया एकवचनम्। अत्र तं कस्य विषये अस्ति? तं राजा दिलीपस्य विषये अस्ति। दिलीपम् इत्यपि वक्तुं शक्नुमः। विस्मितं विस्मितशब्दः पुल्लिङ्ग, विस्मितशब्दः द्वितीया एकवचनम्। अर्थः कः? विस्मितम् आश्चर्यम् अभवत्। आश्चर्यचकितं। सत्यं सत्यं।
विस्मित तत्र विस्मित प्रत्ययः अस्ति। अत्र एकं विषयमस्ति। स्मि इत्युक्ते कोऽपि जानाति वा किम् इति? विशेष अर्थः कः इति कोऽपि जानाति वा? Mहोदय, I lost you. that is भवान् उक्तवान् आश्चर्यचकितः आश्चर्य No, just this प्रातिपदिका स्मि. अस्मि हस् धातुः समानार्थः मन्दहासं स्मैल् प्राबब्ली स्मैल् आङ्ग्लभाषायाः स्मैल् इति अतः एव आगच्छति इति प्रायः अत्र एव from here only this may be the root for the English smile because smi means smile mandahasa. अस्तु ओके महोदय तप्रत्यय तत्र इस् कर्मणि तप्रत्यय कथं he was made आश्चर्यचकितः कर्मणि तव विस्मितः सः न विस्मितः सः न विस्मितः सः इस् अ विशेषणं फॉर सः दिलीपः परन्तु तस्य एव द्वितीयरूपम् अस्ति तस्य एव द्वितीया विभक्ति अस्ति न बट तत्र Vainandini. by Nandini so अस्तु एवं वा अहं चिन्तयामि न जानामि चिन्तनीयं प्रायः अग्रे वदतु महोदय मधुमती महोदय अस्ति वा न श्रूयते महोदय मधुमती महोदय अस्ति वा अस्तु अन्य कोऽपि कर्तुम् इच्छति वा रुक्मिणी महोदय भवती कर्तुम् इच्छति वा महोदय कृपया करोतु ओके विस्मितम् ओके धेनुः उकारान्त स्त्रीलिङ्ग धेनुशब्दः प्रथमा विभक्ति एकवचनं धेनुः नन्दिनी अस्ति उवाच वच् धातुः लिट्लकारः प्रथमपुरुष एकवचनं उक्तवती अवदत् इत्यर्थः सत्यम् उत्तमं ब्रू धातोः अपि समानरूपम् अस्ति कर्तरि लिट् परस्मै मध्ये तत्र वाच एव रूपम् अस्ति क्षम्यतां महोदय उक्तवती दीर्घं टाइपो आमां दीर्घं करिष्यामि न महोदय उक्तवती अस्तु ओके साधो उकारान्त पुल्लिङ्ग साधु शब्दः संबोधन प्रथमा विभक्ति दिलीपस्य विषये अर्थः कः उत्तमपुरुष सज्जन एव मायाम् आकारान्त स्त्रीलिङ्ग
माया शब्दः द्वितीया विभक्ति एकवचनं मायां सिंहम् उत्पन्नविषये नन्दिनी वदति सत्यं सत्यं इल्यूषन् संस्कृते संस्कृते अहं कोशे बहु अन्वेषणं कृतवान् तत्र केवलं मायाशक्तिमिति एव दृश्यते एतदपि सौम्या महोदयया दीयते कोशे अन्य किमपि इन्द्रजालः इत्यादि इन्द्रजालः it sounds right. I mean, we're more आम् illusion is what we want. Indrajala. Yeah. Okay. And then Maya Asmad Dakaranta Tatra Strilinga Asmad Shabdaha Tritiya Ekavachanam. Maya Dhenva उत्तमं धेन्वा नन्दिन्या किमपि उद्भाव्य अव्ययं भूशब्दः उपसर्गः ल्यबन्तं उत्पन्नं कृत्वा अथवा कल्पयित्वा निर्माय एतदपि वक्तुं कल्पयित्वा निर्माय अस्तु अत्र उद्भाव्य इत्यत्र उत् भू सत्यमेव निच् अपि अस्ति अन्ते उद्भाव्य ओके that's उद्भाव्य ओके the niche takes okay अस्तु स्वस्य एव सः निर्माणं न कृतवती किल किमपि मायायाः निर्माणं कृतवती निर्माय परीक्षितः अकारान्त पुल्लिङ्ग परीक्षितशब्दः प्रथमा एकवचनं बट् परन्तु इक्ष् धातुः परि उपसर्गः अगेन् कर्मणि प्रत्यय इत्यहं मन्ये अर्थः कः अर्थः I was tested पर्यायपदं संस्कृते अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा पर्यायपदम् अन्वेषणं न टेस्टेड् परीक्षितः he who was tested अन्वेक्षितः searched अन्वेषिता इत्युक्ते he who was searched इति आगच्छति मम कृते अपि किञ्चित् कष्टम् अभवत् कोशे एवं दीयते परीक्षा सञ्जाता अस्य वाक्यं दीयते What is विमृष्टः विमृष्टः इति सौम्या महोदयया दीयते नूतनमस्ति पदं मम कृते नूतनपदं धातुः धातुपाठे अवलोकितुं शक्नोति वा तथैव कक्षानन्तरं पश्यामः ओके अस्तु देन् असि अस् धातुः लट्लकाररूपः मध्यमपुरुषः एकवचनं अस् धातुः अत् अदादिगणः अदादिगणः परस्मैपदी I don't know Vaidagama. Okay.
असि अस्ति not भूधातोः bhavati. अपि असि एव अस्ति Huh? भूधातोः भूधातोः, yeah. हा, असभुवि इत्यर्थे. It's उक्तवती कुत्र दृष्टवन्तः वयम् उक्तवती अग्रे ऋषिप्रभावात् ऋषिप्रभावात् ऋषि अकारान्त पुल्लिङ्ग ऋषिप्रभावशब्दः पञ्चमी विभक्ति एकवचनं वसिष्ठ अर्थः वसिष्ठस्य शक्त्या वसिष्ठस्य शक्त्या वसिष्ठस्य आम् सत्यं वसिष्ठस्य अनुग्रहेण अनुग्रहेण सत्यम् अनुग्रहमपि वक्तुं शक्नुमः तस्य अनुग्रहमस्ति अनुग्रहं तत्र it's he must have the shakti to do the anugraham, right? satyam. Anyway, samasah agre कुर्मः अस्तु मयि दकारान्त सर्वनामशब्दः तृतीया विभक्ति एकवचनं तृतीया वा no मयि कृतं मयि is प्रातिपदिकं किं तत्र it's not अस्मत् अस्मदेव मया तृतीया विभक्ति मया तृतीया विभक्ति मयि सप्तमी सप्तमी एकवचनम् अर्थं वदतु अर्थं कस्मात् कारणात् मयि सप्तमी विभक्त्यां दत्तं तद् अग्रे पश्यामः परन्तु मयि इत्युक्ते कस्य विषये अस्ति धेनोः विषये नन्दिन्यां विषये अस्तु अहं वक्ष्यामि किमर्थं सप्तमी अस्ति इति अग्रे वक्ष्यामि न अव्ययम् अन्तकः न मीन्स् नेगेटिव् न अव्ययं न एव ओके या अन्तकः अकारान्त पुल्लिङ्ग अन्तकशब्दः यमः इत्यर्थः तत्र प्रथमा एकवचनम् या अपि च अव्ययम् एव अपि एव प्रभुः उकारान्त पुल्लिङ्ग प्रभुशब्दः प्रथमा एकवचनं एकवचनं प्रहर्तुं प्रभुः अर्थः कः अर्थः राजा तत्र राजा नृपः सत्यमेव अस्मिन् सन्दर्भे समर्थः इति सम्यक् अस्ति स्वामी अधिपति नृपः एतत्तु सत्यमेव अन्तकः यमः मयि प्रहर्तुं न प्रभुः he is not capable of doing anything to me okay न प्रभुः न प्रभुः न समर्थः अन्तकः अपि न प्रभुः अन्तकः should come for प्रभुः अन्तकः अपि न समर्थः न प्रभुः प्रहर्तुं तदपि अव्ययं
हृ धातुः प्र उपसर्गः तुमुनन्तः तुमनन्तः अर्थः कः? प्रहर्तुम् अपहर्तुं और ग्रहीतुं ग्रहीतुम् अपहर्तुं प्रायः साधु एव मारयितुम् आक्रमणं कर्तुं मारयितुं तत्र मारयितुं ओके किमुत भवान् उक्तवान् नूतनपदं नूतनमेव पदमस्ति अत्र किम् अव्ययमस्ति उत इत्यपि अव्ययमस्ति ओके किम् उत नो किम् इस् अकारान्त न एकवारं शृणोतु कृपया अव्ययमस्ति अत्र अव्ययद्वयमस्ति परन्तु द्वयोः योजनेन किमुत इति नूतनं पदं तदपि अव्ययमस्ति किम् इस् अव्यय तत्र ओके उत मीन्स् सर्प्रैस् I mean it's like खिल or इत्यपि अर्थः तत्र उत I thought it was like khila no uta is or okay either or evam either astu okay kimuta so अत्र एकवारं पश्यतु अस्तु अन्यहिंस्राः वदतु तदनन्तरं किमुत इत्युक्ते किमिति अहं वक्ष्यामि ओके अन्य हिंस अकारान्त पुल्लिङ्ग अन्य हिंस शब्दः हिंस्र प्रथमा विभक्ति बहुवचनम् अर्थः अन्य पुरुषः who are capable of hurting केवलं पुरुषः एव न any प्राणिनः अन्य क्रूरजन्तवः अन्ये सिंहादयः प्राणिनः अस्तु मणिप्रवाळ एक्स्प्लेनेशन् महोदय मणिप्रवाळ विवरणमेव अत्र नन्दिनी वदति ऋषेः प्रभावम् अस्ति मम उपरि तस्मात् अन्तकः अपि मयि न प्रहर्तुं न प्रभुः so even Yama cannot hurt me what to say of other cruel animals evam artha what to say is kimuta kimuta ityukte what to say of other things so emphasizing with the same meaning in a negation sense so mayi saptami prabhavat mayi vakshami when Yama himself cannot hurt me how can these smaller animals like the simha hurt me evam artha avagatam va sarvaihi kimuta ityukte atra so atra Mahodaya vadat kimuta I understood but the usage of mai I didn't understand mom it should have been mom I feel satyam before that sarvaihi avagatam va kimuta ityukte so atra antakaha na prabhuhu antakaha na samarthaha so therefore when we say kimuta it's like a shorthand for na samarthaha so atra prabhuhu asti instead of prabhuhu if we have some other quality sadhuhu nipunaha or whatever in that case when we use kimuta it will become na nipunaha what to say of others who are not this who do not have the same quality avagatam
अत्र मयि किमर्थं मां प्रहर्तुं न प्रभुः, दट् इस् करेक्ट्, परन्तु संस्कृते मयि seems to be more appropriate. मम मां प्रहरणं मां किमपि कर्तुं दट् इस् करेक्ट्, परन्तु प्रहर्तुं यदि आगच्छति मयि seems to be more appropriate or more commonly used. On me, he cannot do any praharana, he cannot do any attacks. Evam chintayatu. He cannot do any attacks on me. That's the usage in Sanskrit. Ditiya api sadhu, saptami api sadhu. So bhashayaha visheshana. भाषायाः विशेषणम् अस्ति अत्र. सुधा महोदय अवगतम्? अस्तु, अग्रे गच्छामः. समासाः विस्मितं विशेषे समासः अस्ति वा तत्र? नो समासः. उद्भाव्य परीक्षितः ऋषिप्रभावात् ऋषेः प्रभावः तस्मात् ऋषेः षष्ठी तत्पुरुषसमासः. उत्तमम्. साधु वा महोदय? आमाम्, उत्तमम्. ओके. अन्तकः समासः अस्ति. अन्तः करोति, अन्तं करोति इति अन्तकः. एकवारं दृष्टवन्तः वयं. अपि प्रभुः प्रहर्तुं किमुत. यदि अन्तं करोति इति अन्तकः इति स्वीकुर्मः चेत् दट् इस् उपपदसमासः. तत्र का प्रत्यय योजनकारणेन समासः अन्यसमासः अस्ति इति अहं चिन्तयामि. अन्यसमासः वा? the ka pratyaya is not part of upapada samasa. एवं वा? No, kara see kumbhakaraha iti ityeva vadamaha. So kara iti agachati. The ka pratyaya is this something else there. I think, I don't know. I'm a little confused there. मम यथाहं जानामि, क प्रत्यय विकल्पेन योजयितुं शक्नुमः. Oh, so kara iti sthane ka ityapि. न, सर्वत्र अहं न वदामि. यत्र कुत्रापि साधुः अस्ति तत्र स्थापयितुं शक्नुमः इति अहं चिन्तयामि. एकवारं पश्यामः. अन्तं करोति. ओके, अन्तं करोति, अन्तयति. अन्तयति, अन्तं करोति इति उपपदसमासः एव अहं चिन्तयामि. What is कप्रत्यय? का प्रत्यय, but
अन्तं करोति नवुल् प्रत्यय अपि Nul pratyaya. Oh, okay, nul. Okay. वयं न पठितवन्तः nul pratyaya. न न न न पठितवन्तः अत्र पश्यन्तु प्रयोगः साक्षात् श्लोकात् एव अस्ति ऋषिप्रभावान् मयि बहुत्र वयं दृष्टवन्तः एवं प्रायः So कालिदास एव like प्रमाणं तत्र भाषायाः बहु वर्धनं कृतवान् अत्र अन्यहिंस्राः अत्रापि समासः अस्ति समासः अस्ति अन्याः हिंस्राः that is one samas anyaha himsraha is a karmadharaya samasa अन्ये anye I mean anye himsraha is karmadharaya or anye cha himsraha cha dvigu samasah va न न कर्मधारय एव कीदृशः कर्मधारयः विशेषणपूर्व विशेषणपूर्वपदकर्मधारय हिंस्राः अपि समासः अस्ति हिंस्राः तत्र समासः अस्ति वा विग्रहवाक्यं भवेत् समासः कथं समासः अहं न जानामि I'm asking प्रायः विग्रह हिंसं करोति हिनस्ति इति हिंस्रा हिंस्ति इति रा see there is a ra pratyaya that's okay अहं न जानामि रा प्रत्ययः किम् अस्ति तत्र दत्तं शब्द रः and then what is top that is yet another pratyaya टाप् साधारणतया स्त्री प्रत्यय मध्ये बहु प्रत्ययाः सन्ति टाप् इति it gives the a form for स्त्री so that ta and makara न स्वीकृताः आकारान्तः एव so that rakar there is a rikarah dattam tatra अहं न जानामि किम् अस्ति रः ओके कोऽपि जानाति चेत् कृपया वदतु अस्तु अग्रे आकाङ्क्षक्रमेण अन्वयः क्रियापदं द्वयः क्रियापदौ तत्र त्रीणि सन्ति अस्ति इति अध्याहृतपदम् अस्ति ओके सो उवाच कः खा उवाच धेनुः उवाच कां नो धेनुः उवाच साधो इस् प्रथमा सम्बोधन प्रथमा विभक्तिः देन् द्वितीय परीक्षितः असि अत्र दोषः अस्ति केवलं साधो एव सम्बोधनप्रथमा अन्यानि पदानि परीक्षितः प्रथमा विभक्त्यौ एव अग्रे शुद्धिं करोमि ओके द्वितीया विभक्ति विस्मितं तं द्वितीया विभक्ति उवाच धेनुः उवाच अनन्तरं कम् उवाच तम् उवाच कीदृशः तं विस्मितं तं पुनः प्रश्नं पृच्छतु कीदृशं तं कीदृशं
तम् उवाच विस्मितं तम् उवाच how do I say iti uvacha? I mean, दर्शयामि कीदृशं तं विस्मितं किम् इति उवाच okay, kim iti uvacha. Okay. अत्र Okay. समाधाने केवलम् एकमेव पदं न आगच्छति वाक्यम् आगच्छति हे साधो परीक्षितः असि Okay. Okay, parikshitah asti. And then kaya parikshitah maya parikshitah maya parikshitah मया maya न तत्र मया मायाम् उद्भाव्य आगच्छति so the whole thing we have to write. Okay. Kaya parikshitah asi कया परीक्षितः असि asi maya udbhavya maya no maya is mayam how mayam is dvitiya vibhaktau asti tatra maya eva मायाम् उद्भाव्य maya udbhavya मया न मया मायाम् उद्भाव्य परीक्षितः असि मया मायाम् उद्भाव्य okay Maya created by me because of the Maya that is created by me because of and using the Maya created by me you have been tested ityartha न कस्मात् किं कृत्वा उद्भाव्य किं कृत्वा वदतु न जानामि महोदय किं कृत्वा परीक्षितः असि किं कृता ओके किं कृतः परीक्षितः अस्ति मायाम् उद्भाव्य we have to say उद्भाव्य काम् उद्भाव्य मायाम् उद्भाव्य but see kasmat then next one अस्ति तत् तावदेव अग्रे अस्ति इति स्वीक्रियते ऋषिप्रभावात् ऋषिप्रभावात् मयि न अन्तकः अपि प्रभुः प्रहर्तुं there is no क्रियापदः तत्र अस्ति इति अध्याहृतम् अत्र अस्ति द्विवारं स्वीकर्तव्यं प्रथमम् अन्तकः अपि न प्रभुः अस्ति उत अन्य हिंस्राः सन्ति एवं स्वीकरोतु अस्ति तत्र सिंहस्य अन्तकस्य विषये एव अस्ति दिलीपस्य विषयः सत्यं सो अस्ति इति प्रत्यगेव अध्याहृतं तत्र न अस्ति अन्तकः नो प्रभुः न अस्ति कः न प्रभुः अस्ति अन्तकः न प्रभुः अस्ति किं कर्तुं प्रभुः नास्ति प्रहर्तुं प्रभुः नास्ति
कस्मात् कारणात् प्रभुः नास्ति ऋषिप्रभावात् ऋषिप्रभावात् प्रभुः नास्ति मयि सप्तमी कुत्र प्रभुः नास्ति मयि कुत्र तस्मात् पूर्वं किं कर्तुं प्रभुः नास्ति प्रहर्तुम् एतत् स्वीकरोतु तदनन्तरं कुत्र कुत्र प्रहर्तुं न प्रभुः अस्ति मयि ओके मयि प्रहर्तुं प्रभुः नास्ति कस्मात् कारणात् ऋषिप्रभावात् प्रहर्तुं न प्रभुः नास्ति प्रभुः नास्ति किमुत अव्ययं अत्र किञ्चित् भिन्नमस्ति प्रश्नं कथं प्रष्टव्यम् इति अत्र अन्तकः अपि प्रभुः नास्ति so as I said kimuta refers to what to say of other things they are not prabhus also. So whatever the Prabhu is referred to by Kimuta. So kena prabhavaha athava kena samarthaha anya himsraha api na samarthaha na prabhavaha. ओके अवगतं महोदय किञ्चित् भिन्नमस्ति न किञ्चित् महत् प्रथमवारं पश्यामः एतत् सर्वैः अवगतं वा एतत् अस्तु अन्वयं करोतु कृपया झटिति अन्वयम् ओके धेनुः इति मया अद्य कृतं तत्र धेनुः विस्मितं तम् उवाच साधो मया उद्भाव्य मायां परीक्षितः असि अन्तः अपि मयि प्रहर्तुं ऋषिप्रभावात् न प्रभुः किमुत अन्यहिंस्राः सत्यं विस्मितं तं धेनुः उवाच हे साधो मया मायामुद्भाव्य परीक्षितः असि ऋषिप्रभावात् अन्तकः अपि मयि न प्रहर्तुं प्रभुः हिंस्राः किमुता what to say of other animals other क्रूरजन्तवः एवम् आगच्छति अस्तु तात्पर्ये वर्ड बाय वर्ड सब्स्टिट्यूशन मया कृतं परीक्षां किञ्चित् मसालां योजयित्वा लिखन्तु अवगतं वा सर्वैः सुलभमेव किल अस्तु अग्रे गच्छामः भवता विवरणं कृतात् परम् अवगतं सुलभमेव अस्तु धन्यवादः हर्ष महोदय झटिति आरम्भं करोतु कृपया लेट्स् कैच अप भक्त्या गुरौ मय्यनुकम्पया च प्रीतास्मि ते पुत्रवरं वृष्णीव वृणीष्व न केवलानां पयसां प्रसूतिं वेहि मां कामदुधां प्रसन्नाम् एतत् पदं पुनः पठतु कामदुधां
दुघाम घ ग घ घ काम दुघाम काम दुघाम एतत् पदं प्रसूतिम अवेहि प्रसूतिम् अवेहि सम्पूर्णम् भक्त्या गुरौ मय्यनुकम्पया च प्रीतास्मि ते पुत्रवरं वृष्णीव वृणीष्व न वृणीष्व न केवलानां पयसां प्रसूतिम् अवेहि मां कामदुघां प्रसन्नाम्। भक्त्या गुरौ मय्यनुकम्पया च प्रीतास्मि ते पुत्र वरं वृणीष्व न केवलानां पयसां प्रसूतिम् अवेहि मां कामदुघां प्रसन्नाम् अग्रे नन्दिनी वदति गुरौ भक्त्या गुरुः प्रति तव भक्तिः अस्ति तस्मात् कारणात् मयि अनुकम्पया अनुकम्पया इत्युक्ते दया दया उत्तमं वयं दया दृष्टवन्तः इतः पूर्वं मम करुणा कृते भवान् दयां प्रदर्शितवान् कारणद्वयात् अहं प्रीता अस्मि ते टुवर्ड्स् यू तुभ्यम् अहं प्रीतास्मि वरं वृणीष्व वृणीष्व इत्युक्ते स्वीकरोतु स्वीकुरु भवान् गुरुं प्रति भक्तिं प्रदर्शितवान् मम प्रति दयां प्रदर्शितवान् अतः अहं प्रीता अस्मि हे पुत्र तव तुभ्यं तव प्रति प्रीता अस्मि वरं स्वीकरोतु न केवलानां पयसां प्रसूतिम् अवेहि अवेहि इत्युक्ते जानीहि उत्तमं जानीहि प्रसूतिम् इत्युक्ते सुधा महोदय should know Telugu द्विज also we have this द्विज Produce. reproduce reproduce giving birth द्विज द्विज we can say द्विज द्विज means द्विजा द्विजा Dvija is twice born. द्विवारं यस्य जन्म भवति प्रसूति इत्युक्ते द एक्ट ऑफ रिप्रोडक्शन वत्सस्य जननं कारयति अत्र तेलुगु भाषायामपि यदि कोऽपि चिकित्सालयं गच्छति चेत् तस्य लिखितमस्ति प्रसूति वार्ड इति लिखितमस्ति सो मेटर्निटी वार्ड इत्यस्य तेलुगु रूपं प्रसूति वार्ड इति लिखितमस्ति मेटर्निटी रिप्रोडक्शन इत्यर्थः पयसाम पयः दुग्धं दुग्धं केवलानां न केवलम् अहं दुग्धं दास्यामि एवमेव मां न जानीहि अहं प्रसन्नां कामदुघाम् अस्मि एतावत् पर्यन्तं दिलीपः नन्दिनी का इति न जानाति सः चिन्तयति ऋषेः एका धेनुः अस्ति केवलं दुग्धं ददाति इति अतः एव सा वदति मम केवलं पयसां पयः यदि पयसां मिल्क प्रोड्यूसिंग कौ रूपेण मा पश्यतु अहं साक्षात् कामधेनुः अस्मि कामदुघाम् अहं कामं वाञ्छां किं पूरीकर्तुं शक्नोमि अहं कामधेनुः एव अस्मि
कीदृशां कामदुघां प्रसन्नां कामदुघाम् अस्मि. So why does she say that? So don't think that I am just a milk producing cow. I am Kamadhenu herself. Ataha eva varam vrunishva. So don't restrict your whatever you are seeking from me to thinking that I can give you only milk. I am Kamadhenu. I can give you anything you want. Ataha tat चिन्तयित्वा वरं वृणीष्व. वरं स्वीकरोतु. वरं किं आवश्यकमिति पृच्छतु. महोदय, नन्दिनी कामधेनोः वत्सा एव. वत्सा एव सत्यं, परन्तु तत्र कामधेनोः यद्यत् शक्तिः अस्ति नन्दिन्याः अपि अस्ति. So she is not literally Kamadhenu, but she has the same boon-giving capabilities of Kamadhenu. Equivalent to Kamadhenu in giving varas. Avagatam va? Shlokam? सामान्यार्थं पठतु. सामान्यर्थः नन्दिनी उक्तवती वत्स तव गुरुभक्त्या अपि च मम प्रति दयया अहं सन्तुष्टा अस्मि. अतः अहं वरं दास्यामि. यथेच्छं पृच्छतु. अहं तु साक्षात् कामधेनुः अस्मि. सुलभमेव किल? पदविच्छेदं करोतु. ओके. भक्त्या गुरौ मयि अनुकम्पया च प्रीता अस्मि. ते पुत्र वरं वृणीष्व. न केवलानां पयसां प्रसूतिम् अवेहि मां कामदुघां प्रसन्ना. उत्तमम्. भक्त्या गुरौ मयि अनुकम्पया च प्रीता अस्मि. ते पुत्र वरं वृणीष्व. न केवलानां पयसां प्रसूतिम् अवेहि मां कामदुघां प्रसन्नाम्. सन्धिकार्यं करोतु. सन्धि मयि अनुकम्पया तत्र यण् सन्धि अस्ति. प्रीता अस्मि सवर्ण दीर्घ संधि. वरं वृणीष्व अनुस्वार संधि. प्रसूतिं तत्र मां कामदुघां तत्र दुघां अनुस्वार संधि. सत्यं, तावदेव. मयि अनुकंपया यण् संधि. प्रीता अस्मि सवर्ण दीर्घ संधि. अन्यत्र अनुस्वार संधि. व्याकरण भक्त्या इकारांत स्त्रीलिंग भक्ति शब्द तृतीया विभक्ति एकवचनम. अर्थः भक्त्या प्रीति प्रीत्या अपि वक्तुं शक्नुमः. सेवया, सेवया, श्रद्धया, सेवानिष्ठया. गुरौ उकारांत पुल्लिंग गुरु शब्द सप्तमी विभक्ति एकवचनम. अर्थः वसिष्ठे सप्तमी विभक्ति. मयि दकारांत सर्वनाम अस्मत् शब्द सप्तमी विभक्ति एकवचनम. मयि सो नंदिन्याम अनुकंपया अनु उपसर्ग कम अनुकंपया अनुकंपा
सो आकारांत स्त्रीलिंग अनुकंपा शब्द तृतीया विभक्ति एकवचनम दयया करुणया ओ उत्तमम् कृपया कृपया हम्म, च अव्ययम प्रीता आकारांत स्त्रीलिंग प्रीता शब्द प्रथमा विभक्ति एकवचनम हम्म। प्रीता स्नेह स्नेह सन्तुष्टा इति प्रायः साधु भवेत् आम् प्रसन्ना आनन्दिता प्रसन्न आनन्दयुक्ता आह्लादिता एतत् सर्वं कोशे सन्ति आम् अस्मि अस् धातुः परस्मैपदी लट् लकार उत्तम पुरुष उत्तम पुरुष एकवचनम् अस्मि अस्मि एव भवामि भवामि ते ते मीन्स युष्मत् शब्द दकारांत युष्मत् शब्द सर्वनाम शब्द चतुर्थी विभक्ति ते तुभ्यम तुभ्यम् एकवचनम् पुत्र अकारांत पुल्लिंग पुत्र शब्द संबोधना प्रथमा एकवचनम् पुत्र वत्स वत्स वरम अकारांत पुल्लिंग वर शब्द द्वितीया विभक्ति एकवचनम् वरम अभी वरम ददाति तत्र पर्यायपदं किञ्चित् कठिनमस्ति एकमेव मया दृश्यते ईप्सितं पून् आङ्ग्लभाषया वृणीष्व अहम मे बी अकारांत पुल्लिंग no it's swi guru like so it's क्रियापदं kriyapadam so it's vrun अत्र we can make some guesses वृणीष्व just by the form it will probably be मध्यम पुरुष एकवचन मध्यम पुरुष लोट लकार सत्यं so we can make a lot of guesses धातुः कः इति वृधात् everything else you guessed correctly वृधात् okay and it's आत्मनेपदी अस्ति न एव केवलानां के अकारांत पुल्लिंग केवल शब्द षष्ठी विभक्ति बहुवचनम् केवल एकानां प्रायः स्वीकर्तुं शक्नुमः पर्यन्तं नितराम् एतदपि अस्ति अत्र केवला स्त्रीलिङ्गरूपम् अस्ति स्त्रीलिङ्ग न स्त्रीलिङ्ग केवलः नन्दिनी विषय अस्ति केवल महोदय पयसाम् इति पदस्य विशेषणं तत्र सत्यं केवलानां पयसां सत्यं किमर्थं बहुवचने अस्ति वक्ष्यामि पयस् शब्द सकारांत पयस् शब्द षष्ठी विभक्ति बहुवचनम् सो दुग्धानां सत्यं दुग्धानां क्षीराणां सत्यम् अत्र किमर्थम् इति सो मम कृते अपि प्रश्नः अगच्छत्
सो सौम्या महोदयायाः वीडियो दृष्टवान् तत्र सा वदति मल्लिनाथेन अपि तस्य विवरणं नास्ति इति सा चिन्तितवती छन्दकारणात् बहुवचनम् अस्ति इति other reason she was guessing was one is for chandas, the other reason was to indicate I can give you many boons, so that is why prayah Kalidasa used a bahuvachana. So don't restrict yourself to just one boon. I can give you many boons. Iti, so she wanted to indicate that. So that is why Kalidasa probably used bahuvachanam iti Saumya Mahodaya uktavati. तदेव अर्थः चेत् केवलानां should be like कामदुगां तत्पदस्य विशेषण न अग्रे न केवलं केवलानां पयसां प्रसूतिं न अवेहि माम प्रसन्नां कामदुग्धाम् अवेहि. So don't think of me as just a milk producing cow. Think of me as a happy kamadhenu. प्रसूतिम इकारांत स्त्रीलिंग प्रसूति शब्द द्वितीया विभक्ति एकवचनम पर्याय पदम प्रसवम उद्भवम to produce, to give birth. अत्र तिन् प्रत्यय अस्ति स्मरन्ति वा कोऽपि तिन् प्रत्यय किमर्थम् उपयुज्यते? When we want to have a pada that ends in a ikara, so prasu and we want a ikara, prasuti. I think we use for gati shabda. Tin pratyaya. Gam plus tin gati prayah. Avehi. It's dhatu, as dhatu. अत्रापि किं गेस् कर्तुं शक्नुमः? अवेहि पुरुषः कः? मध्यम पुरुष लोट लकार एकवचनं जानीहि सत्यम् इति धातु अव इति उपसर्गः इति धातुः अस्ति बहुवारम् आगत किन्तु न स्मरामि सत्यं विद्धि जानीहि परन्तु भवती तस्य अर्थं स्मरति अर्थं स्मरति स्मृतवती अस्तु माम् अस्मत् दकारान्त अस्मत् सर्वनाम शब्द द्वितीया विभक्ति एकवचनम् माम् इत्युक्ते अत्र कस्य विषयः अस्ति? नन्दिनीं नन्दिनीं सत्यं कां दुघां I think द्वितीया विभक्ति काम दुधा आकारांत स्त्रीलिंग काम दुधा शब्द द्वितीया विभक्ति एकवचनम कामदुघाम् तत्र अर्थमस्ति सर्वकामदात्री कामधेनुम्. So one who can give whatever इच्छा अस्ति वाञ्छा अस्ति तस्याः दात्री अस्ति. प्रसन्नाम आकारांत स्त्रीलिंग प्रसन्ना शब्द
द्वितीया विभक्ति एकवचनम हर्षिताम क्षम्यतां प्रीतां हर्षितां भवत्याः नाम्ने अस्ति प्रसद्ता सत्यं सता प्रत्यय अस्ति सा ता प्रत्ययः अस्ति प्रसन्ना प्रसन्ना ओके समासाः एकः अस्ति समासः कामदुघाम् सो कामस्य दुःखं तं कामस्य दुःखा तं षष्ठी पुरुष अत्र दुघा इत्युक्ते दुःखा ददाति सत्यं तो कामं ददाति इति कामदा सो इक्वलेंट सो कामं ददाति तं सो उपपद उपपदसमासः अत्र कामं कामान् दोग्धि दोग्धि इति कामदुघा ओके ताम् उपपदसमासः उत्तमम् धन्यवादः हर्षमहोदय क्षम्यतां सुधा महोदय प्रश्नान् पृच्छति वा प्रयत्नं कर्तुम् इच्छति वा धन्यवादः प्रयत्नं करिष्यामि महोदय झटिति करोतु अस्मि इति स्वीकरोतु प्रथमम् अस्मि अस्मि काम अस्मि प्रीता अस्मि अस्मि अहम् अहं नन्दिनी काम अस्मि प्रीता अस्मि पुनः का अस्मि प्रीता अस्मि उत्तमम् प्रीता अस्मि कया प्रीता अस्मि अनुकम्पया प्रीता अस्मि देन् मयि अनुकम्पया कस्मिन् नो नाट् कस्मिन् कस्यां न मयि सप्तमी राइट so it should be kasyam or अस्तु kasyam anukampaya then I'll say mayi अस्तु and then पुनः कया भक्त्या then kasmin bhaktya gurau bhaktya सत्यं कस्मिन् भक्त्या गुरौ कम्प्या अनुकम्पया कस्मिन् अनुकम्पया this should be kasyam I'll change it kasyam and then that's it प्रीता okay te is kasmai kasmai prita te kasmai prita te and then can I take vrunishva first part of the shloka is done second part is just varam vrunishva vrunishva varam vrunishva kam vrunishva varam vrunishva kim vrunishva kim varam vrunishva then avehi अस्ति एकवारं न
केवलानां पयसां प्रसूतिं न अवेहि कामदुःखा प्रसन्नां कामदुःखाम् अवेहि अवेहि सो प्रथमं न न अवेहि अवेहि करोतु न अवेहि काम न अवेहि पयसां न काम न अवेहि माम काम न अवेहि माम न अवेहि पुनः काम न पयसाम् एंड केवलानां षष्ठी विभक्त्याम् अस्ति ओ राइट आम महोदय सो काम न अवेहि माम न अवेहि देन केवलानां पयास सो षष्ठी प्रसूतिम् इत्यपि द्वितीयाम् अस्ति प्रसूतिम् काम न अवेहि प्रसूतिं न अवेहि काम न अवेहि प्रसूतिं न अवेहि अग्रे वदतु then kamadugam and prasannam will come with abehi न अवेहि सत्यं कामदुगां प्रसन्नाम् abehi so here getting this शनैः don't rush kasyaah no not kasyaah kayoh kasam अत्र केवलानां पयसां केवलानाम् इति स्त्रीलिङ्गं नपुंसकलिङ्गं नपुंसकलिङ्ग केषां प्रसूतिं न अवेहि पयसां then कासां केवलानां अस्तु कीदृशीं न अवेहि so it's a little hard to do it that way कीदृशीं न अवेहि केवलानां पयसां no यथा भवती कृतवती प्रायः कर्तुं शक्नुमः परन्तु अत्र नपुंसकलिङ्गम् अस्ति स्त्रीलिङ्गम् किञ्चित् कठिनं भवति अतः एवं रीत्यापि कर्तुं प्रायः सुलभं भवेत् अग्रे अवेहि प्रसन्नां का अवेहि no mom so it is kam avehi mam avehi कीदृशीं माम अवेहि प्रसन्नां माम अवेहि and then पुनः कीदृशी प्रसन्नां माम अवेहि कामदुगां कीदृशी न कीदृशीं सत्यं काम अवेहि माम अवेहि कीदृशी मा अवेहि कामदुघां सत्यं सुलभमेव किल अन्वयं करोतु महोदय एकः प्रश्नः पयसाम् इति एकवचने अस्ति बहुवचनम् अस्ति पयसाम् ओके सो केवलानाम् अपि स्त्रीलिङ्गे नपुंसकलिङ्गे न स्त्रीलिङ्गे बहुवचने अस्ति पयस् एकक्षणं पयः पयसी पयांसि पयसः पयसोः पयसाम् बहुवचनम्
सो तत्र केवलानाम् इति पयसाम् इति पदस्य विशेषणः सो तत्र केवलमपि नपुंसकलिङ्गे भवितुम् अर्हति Um, नपुंसकलिङ्गे भवति चेत् then प्रायः विशेषणं नास्ति विशेषणं नास्ति ओ ओ ओ प्रायः ओ अस्तु अस्तु most likely it's not a visheshana. Okay. Don't think Mahodaya, as solely a milk producing cow. Solely milk producing, literal translation. Vadati Sudha Mahodaya. I always thought paya was water. Asti. Jalamapi asti artha. Mahodaya. Asti. Payas. समुद्रविषये on occasions because of the churning it looks very white and tat samaye tad milk iti uchyate. सत्यम् उत्तमं जलमपि अस्ति दुग्धमपि अस्ति दुग्धं क्षीरं jalam vari ambu, so both are used probably for the reason that Rukmini Mahodaya said it is also used for kshiram. Uttamam. Astu anvaya krame anvayam It should begin with He Putra. Gurau Bhaktya Mai Anukampaya cha Te Prita Asmi. Uttamam. Varam Vrunishva. Uttamam. Mam Kevalanam Payasam Prasutim Kevalanam Payasanam Prasutim Na Avehi Prasannam Kamadhugam Avehi. Uttamam. Uttamam. सर्वैः अवगतं वा सुलभमेव किल After you explained Mahodaya. प्रश्नाः सन्देहाः सन्ति वा अस्तु मङ्गलश्लोकं कृत्वा समापयामः अग्रिमगुरुवासरे रामनारायण महोदयः प्रायः अलङ्कारः इति पाठयति I don't know what order he wants to do Chandas and Alankara but he will be teaching for the next 8 to 9 Guruvasaras. So we have 2 more shlokas left. I would like to take it on next Saturday. Not the day after tomorrow, but the one after that. 9th, 10th, 11th, 18th. October 18th. So that will finish our syllabus for Anvaya Rachana. I hope you can all attend the 18th class. But please attend the class on the 16th for sure. So those are the 2 remaining topics, Alankara and Chandas. Ramnarayan Mahodaya will teach. Harsha Mahodaya, vadatu. 16th I cannot become. Oh, you have to work on that day. No, aham तीर्थयात्रां गच्छामि. Oh, कुत्र गच्छति? अत्र अमेरिका मध्ये अहं मम पतिः
एकादश शनिवासरे गच्छति, शुक्रवासरे पुनः आगच्छति, किन्तु अहम् एव्री मार्निंग लाइक प्रतिदिनं प्रातःकाले गच्छति, सायंकाले पुनः आगमिष्यति. क्षम्यतां Because महोदय। of my mother, I cannot go with him. क्षम्यतां, शनिवासरे मम दोषः एव कक्षा स्थापयितुं। No. October 18th, I will be here. Only this set. अच्छा, 16th, only Thursday. गुरुवासरे अहं न अस्तु। गुरुवासरे. अहं मङ्गलश्लोकं वक्ष्यामि, अनन्तरं प्रश्नाः सन्ति चेत् पृच्छन्तु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।